up to 6th standard. The winner, Shreya Vishwadhan. Topic, Vivekananda. नमो नमः। अद्य अहं विश्वसंस्कृतदिवसस्य शुभ अवसरे स्वामी विवेकानन्दस्य विषये लघुभाषणं साझा कर्तुम् इच्छामि। स्वामी विवेकानन्दः भारतमातुः महान् पुत्रः आसीत्। सः महापुरुषः आसीत्। तस्य नाम सर्वे जानन्ति। तस्य चरितं सर्वदा स्मरणीयं भवति। तस्य महापुरुषस्य जन्म कलकत्ता नगरे 1863 तमे वर्षे अभवत्। तस्य पिता विश्वनाथ दत्तः, तस्य माता च भुवनेश्वरी देवी। बाल्यकालस्य तस्य नाम नरेन्द्रनाथः आसीत्। नरेन्द्रः बाल्यात् एव क्रीडापटुः, दयालुः, विचारशीलः च आसीत्। सः अत्यन्तं मेधावी छात्रः आसीत्। आध्यात्मविषये तस्य महती रुचिः आसीत्। युवावस्थायां सः ब्रह्मसमाजं प्रति आकृष्टो अभवत्। सः रामकृष्णपरमहंसमहोदयस्य शिष्यत्वं गृहीतवान्। पश्चात् सः विवेकानन्द इति नाम्ना प्रसिद्धः अभवत्। सः 25 तमे वर्षे सम्पूर्णस्य भारतस्य भ्रमणं कृतवान्। 1893 ईस्वीवर्षे अमेरिकादेशस्य शिकागो नगरे विश्वधर्मसम्मेलनम् अभवत्। भारतस्य प्रतिनिधिरूपेण सः तत्र गतवान्। तस्य उपदेशानां सारः अस्ति: निर्भयः भवः, शूरवीरः भवः, राष्ट्रदेवः भवः, विपन्नः भवः। हृदयस्य मस्तिष्कस्य च विग्रहे हृदयस्य अनुसरणं कुरु। उद्दिश्य जाग मां निवर्त्य यावत् लक्ष्यं न प्राप्यते। स्वामी विवेकानन्दः मुख्यतया प्रेरिताः आसन्। 1902 तमे वर्षे जुलै मासस्य 4 दिनाङ्के अस्य महापुरुषस्य मृत्युः अभवत्। अद्यत्वे अपि तस्य विचाराः अस्मान् प्रेरयन्ति। धन्यवादः। We would like to bring to your kind notice that today's performance here are the winners of various